नमः सर्वेभ्यः। अस्माकं न्यायवर्गे भवतां सर्वेषां स्वागतम्। इदानीं पृथ्व्यादित्रिकस्य निरूपणं कृतम्। इदानीं वायोः निरूपणं तर्कसङ्ग्रहदीपिकायाम् अस्माभिः कृतं, तत् साधितम्। इदानीं न्यायबोधिनीकारः किं वदति इति पश्यामः। एवं पृथ्व्यादित्रिकं निरूप्य वायुं निरूपयति रूपरहित इति। रूपरहितत्वे सति स्पर्शवत्वं वायोः लक्षणं। सति सप्तम्याः विशिष्टार्थकतया रूपरहितत्व विशिष्टस्पर्शवत्वं वायोः लक्षणं। विशेषणांश अनुपादाने स्पर्शवत्वमात्रस्य लक्षणत्वे पृथ्व्यादित्रिके अतिव्याप्तिः। तद्वारणाय विशेषणोपादानं। तावन्मात्र उपादाने आकाशादौ अतिव्याप्तिः। तद्वारणाय विशेष्योपादानम्। अतिव्याप्तिर्नाम अलक्ष्ये लक्षणसत्वं। यथा गोः सिंगित्वं लक्षणं कृतं चेत् लक्ष्यभूत गोभिन्नमहिषादौ अतिव्याप्तिः। तत्रापि सिंगित्वस्य विद्यमानत्वात् अव्याप्ति नाम लक्ष्यैकदेश अवृत्तित्वम्। लक्ष्यैकदेशे लक्ष्यता अवच्छेदकाश्रयीभूते क्वचित् लक्ष्ये लक्षण असत्वम् अव्याप्तिः इत्यर्थः। यथा गोः नीलरूपवत्वं लक्षणं कृतं चेत् लक्ष्यता अवच्छेदक आश्रयीभूत श्वेतगवी अव्याप्तिः। तत्र नीलरूपाभावात्। असम्भवः नाम लक्ष्यमात्रे कुत्रापि लक्षण असत्वम्। यथा गोः एकशपवत्वं। गोसामान्यस्य द्विशपवत्वेन एकशपवत्वस्य कुत्रापि असत्वात्। अतिव्याप्ति असम्भावानां निष्कृष्टलक्षणानि। लक्ष्यता अवच्छेदक सामानादिकरण्ये सति लक्ष्यता अवच्छेदक अवच्छिन्न प्रतियोगिता भेद सामानादिकरण्यम् अतिव्याप्तिः। अव्याप्तिः तु लक्ष्यता अवच्छेदक सामानादिकरण अत्यन्ताभाव प्रतियोगित्वम्। असम्भवः तु लक्ष्यता अवच्छेदक व्यापकीभूताभाव प्रतियोगित्वम् इति अत्र न्यायबोधिनीकारः वदति। तर्हि इदानीं तत्र किञ्चित् वयं पश्यामः। तत्र लक्षणं किम् उक्तं? रूपरहितत्वे सति स्पर्शवत्वं वायोः लक्षणम् इति उक्तं। सति सप्तम्याः विशिष्टार्थकत्वात् समानाधिकरण्य विशिष्टार्थकत्वात् समानाधिकरण्यसम्बन्धेन रूपत्वावच्छिन्न प्रतियोगिताकाभाव विशिष्टस्पर्शवत्वं वायोः लक्षणम्। इत्युक्ते रूपरहितत्वे सति स्पर्शवत्वं वायोः लक्षणम् इति अत्र उक्तम्। अत्र सतिसप्तम्याः प्रयोगः क्रियते। सामान्यतया सतिसप्तम्याः प्रयोगः यदा क्रियते तदानीं यदा एकं वाक्यं वक्तव्यं चेत् यदा वृष्टिः भवति तदा सस्यं वर्धते, यदा तदा इति तत्र कालक्रमस्य बोधः भवति। सामान्यव्याकरणे सतिसप्तमी केवलं कालक्रमं बोधयति, परन्तु अत्र न्यायबोधिन्यां न्यायग्रन्थेषु लक्षणपरिष्कारकाले सतिसप्तमी इत्यस्य अर्थः अस्ति विशिष्टः इति अर्थः। तर्हि रूपरहितत्वे सति स्पर्शवत्वम् इति वयं वदामः चेत् अत्र रूपरहितत्वम् इति विशेषणम् अस्ति, स्पर्शवत्वम् इति विशेष्यमस्ति। रूपरहितत्वविशिष्टस्पर्शवत्वं वायोः लक्षणम् इति विशेषणविशेषभावः अस्ति। तर्हि अत्र विशेषणपदं रूपरहितत्वम् इति पदं वयं त्यजामः। लक्षणे केवलं स्पर्शवत्वम् इति एव वयं वदामः। इत्युक्ते तत्र यदि वयं वदामः रूपरहितत्वविशिष्टस्पर्शवत्वम् इति वयं वदामः चेत् वायुः इति तादृशपदार्थः यत्र रूपस्य अभावः अस्ति अपि तु स्पर्शः विद्यते। रूपस्य अभावः वर्तते, स्पर्शः विद्यते इति तत्र सतिसप्तम्याः प्रयोगः अस्ति। इति अनयोः विशेषणविशेषभावः अस्ति। रूपरहितत्वम् अनन्तरं स्पर्शवत्वं विशेषणविशेषभावः अस्ति। यदि अत्र
इत्युक्ते तत्र विशेषणभागः अस्ति, भागः अस्ति। विशेषणभागः सति सप्तम्याः भागः, विशेषभागः अन्यः भागः। यदि तत्र विशेषणभागं वयं त्यजामः, केवलं स्पर्शवत्वम् एव लक्षणं, वायोः लक्षणम् इति वयं वदामः चेत्, स्पर्शवत्वम् इति वदामः चेत् तर्हि पृथ्वी तेज जल पृथिव्यां जले तेजसि अपि स्पर्शः वर्तते, अतः तत्र अतिव्याप्तिः दोषः जायते। तादृशदोषस्य वारणाय विशेषणपदं दातव्यं। रूपरहितत्वे सति इति वयं वदामः चेत् पृथ्व्यादिषु तु रूपं वर्तते, रूपरहितत्वं नास्ति इति कृत्वा अत्र लक्षणं तत्र न गच्छति। यदि वयम् अत्र केवलं विशेषणपदमेव वयं वदामः, रूपरहितत्वम् एव लक्षणं वयं वदामः, विशेष्यं वयं त्यजामः, तर्हि रूपरहितत्वं तु आकाशकालदिक् आदिषु अपि रूपं नास्ति, अतः तत्र अतिव्याप्तिः भवति। तद्वारणाय स्पर्शवत्वम् इति वयं वदामः। आकाशादिषु रूपरहितत्वं वर्तते, परन्तु तत्र स्पर्शवत्वं नास्ति इति कृत्वा एतादृशलक्षणं तु केवलं वायौ एव भवति, न तु आकाशादिषु। तर्हि तदनन्तरं तत्र किम् उक्तं, तदर्थं तत्र उक्तमस्ति सति सप्तम्याः विशिष्टार्थकतया रूपरहितत्वविशिष्टस्पर्शवत्वं वायोः लक्षणं। तर्हि विशेषणविशेषभावः अस्ति इति उक्तं। विशेषण अंश अनुपादाने यदि विशेषण अंशं त्यजामः, स्पर्शवत्वमेव लक्षणमिति वयं वदामः चेत्, यथा मया उक्तं स्पर्शवत्वं तु पृथ्व्यादिषु वर्तते इति कृत्वा अतिव्याप्तिवारणाय विशेषणपदं रूपरहितत्वम् इति दातव्यं। यदि केवलं तत्र विशेषणपदमेव स्वीकुर्मः, रूपरहितत्वम् इति वदामः, तर्हि रूपरहितत्वं तु आकाशादिषु अपि रूपरहितत्वं वदामः। तर्हि स्पर्शवत्वम् इत्यपि योजयामः चेत् तदानीम् आकाशे तु स्पर्शवत्वं नास्ति इति कृत्वा अतिव्याप्तिः न भवति। इदानीं ततः अग्रे शुद्धलक्षणस्य लक्षणं किम् इति अपि अत्र अग्रे उच्यते। यस्मिन् लक्षणे अतिव्याप्ति अव्याप्ति असम्भवदोषाः न भवन्ति, तादृशलक्षणमेव शुद्धं लक्षणं। तर्हि दोषत्रयं, लक्षणस्य प्रयोजनं दोषत्रयं न भवेत्। न्यायशास्त्रे कस्यापि पदार्थस्य तत्त्वज्ञानाय लक्षणं क्रियते, लक्षणम् अनिवार्यं भवति। लक्षणप्रमाणाभ्यां हि वस्तुसिद्धिः इति एकं वचनमस्ति। तर्हि दोषरहितम् असाधारणधर्मम् एव लक्षणम् इति वयं वदामः। यदि लक्षणे दोषाः भवन्ति तर्हि दुष्टलक्षणम् इति वदामः। तर्हि अत्र न्यायबोधनिकारः अत्र त्रीन् दोषान् सोदाहरणं निरूपयति। प्रथमम् अतिव्याप्तिदोषः। अतिव्याप्ति नाम अलक्ष्ये लक्षणसत्वं। यत् लक्षणं यस्य लक्षणं क्रियते तदेव लक्ष्यं, तर्हि लक्षणं लक्ष्ये एव भवेत्। यदि लक्षणं लक्ष्यं विहाय अन्यत्र अलक्ष्ये अपि गच्छति तर्हि सा अतिव्याप्तिदोषः। यदि उदाहरणार्थं यदि वयं वदामः गोः लक्षणं शृङ्गित्वम् इति वयं वदामः, तर्हि एतादृशलक्षणं शृङ्गित्वम् इति लक्षणं अत्र लक्ष्यं विहाय अन्यत्र अपि गच्छति। लक्ष्यभूतायाः गोः भिन्नेषु महिष्यादिषु मृगादिषु अपि शृङ्गानि वर्तन्ते, अतः शृङ्गित्वं तु महिष अज इत्यादिषु अपि वर्तन्ते इत्यादिषु वर्तते, अतः शृङ्गित्वं गोः लक्षणम् इति वयं वदामः चेत् तद् लक्षणम् अतिव्याप्तिदोषग्रस्तं वर्तते। तर्हि अव्याप्ति इति द्वितीयमस्ति। अव्याप्ति नाम लक्ष्यैकदेश अवृत्तित्वम्, अर्थात् लक्ष्यस्य एकस्मिन् भागे लक्षणस्य अभावः। यदि लक्षणमिति स्वीकुर्मः तद् लक्षणं सर्वेषु लक्ष्येषु न घटते, केवलं कतिपयेषु एव घटते, तर्हि तदानीम् अव्याप्तिदोषः इति वयं वदामः। इदानीम् उदाहरणार्थं यदि गोः लक्षणं नीलरूपवत्वम् इति वदामः, तर्हि याः गावः श्वेताः रक्ताः च सन्ति अथवा सन्ति, तासु गोषु नीलरूपं नास्ति, नीलरूपस्य अभावः अस्ति, अतः नीलरूपवत्वम् इति लक्षणं वदामः चेत् नीलरूपवत्वं
इत्युक्ते नीलरूपं सर्वासु गोषु नास्ति इति कृत्वा अव्याप्तिदोषः, श्वेतगवी नीलरूपं नास्ति इति कृत्वा अव्याप्तिदोषः भवति। असम्भवदोषः, असम्भवः नाम लक्ष्यमात्रे कुत्रापि लक्षण असत्वं, लक्ष्ये कुत्रापि लक्षणं नास्ति, तदानीम् असम्भवदोषः। यद् लक्षणम् इति स्वीकुर्मः तद् कस्यापि लक्ष्यस्य शरीरे न घटितं तर्हि तद् लक्षणं दुष्टं भवति। उदाहरणार्थं यदि गोः लक्षणम् एकशपवत्वम् इति वदामः तर्हि इदं लक्षणम् असम्भवदोषग्रस्तं वर्तते। किमर्थं चेत् गवां सामान्यतया द्विशपवत्वं वर्तते, एकशपवत्वं कुत्रापि नास्ति। अतः एकशपवत्वं गोः लक्षणम् इति वदामः चेत् एतद् लक्षणम् असम्भवदोषग्रस्तं वर्तते। तदेव तत्र ग्रन्थे उक्तमस्ति, अतिव्याप्ति नाम अलक्ष्ये लक्षणसत्वं, यथा गोः शृङ्गित्वं लक्षणं कृतं चेत् लक्ष्यभूता गोभिन्नमहिषादौ अतिव्याप्ति, तत्रापि शृङ्गित्वस्य विद्यमानत्वात् इति इदानीं मया उक्तमस्ति। शृङ्गित्वम् इति लक्षणमस्ति चेत् महिषादिषु अपि शृङ्गित्वं भवति, अतः अतिव्याप्तिदोषः। अव्याप्ति नाम लक्ष्यैकदेश अवृत्तित्वं, लक्ष्यैकदेशे लक्ष्यतावच्छेदक आश्रयीभूते क्वचित् लक्ष्ये लक्षण असत्वम् अव्याप्तिः। तर्हि इदानीं नीलरूपवत्वम् इति वयं वदामः चेत् नीलरूपं सर्वासु गोषु न वर्तते, कासुचित् एव वर्तते, कासुचित् न वर्तते। अतः एतादृशलक्षणं सर्वत्र न वर्तते, अव्याप्तिः। कासुचित् गोषु नीलरूपवत्वं न भवति इति कृत्वा अव्याप्तिः। लक्ष्यैकदेशे लक्ष्यता अवच्छेदक आश्रयीभूते, लक्ष्या अस्ति गौः, तत्र विद्यमानः धर्मः अस्ति लक्ष्यता, लक्ष्यतायाः अवच्छेदकधर्मः अस्ति गोत्वं। गोत्वं यत्र यत्र भवति, गोत्व आश्रयीभूते गोषु सर्वत्र गोत्वं भवति, परन्तु सर्वत्र नीलरूपवत्वं न भवति इति कृत्वा, श्वेतगवि नीलरूपवत्वं नास्ति इति कृत्वा तादृशगवि लक्षणं न घटते, नीलरूपवत्वं न घटते इति कृत्वा अत्र अव्याप्तिदोषः। यथा गो नीलरूपवत्वं लक्षणं कृतं चेत् लक्ष्यता अवच्छेदक आश्रयीभूते भूतश्वेतगवि अव्याप्तिः, तत्र नीलरूप अभावात् इति अत्र इदानीम् उक्तं। तत्र नीलरूपं लक्षणम् इति स्वीकुर्मः चेत् लक्ष्यता अवच्छेदक आश्रयीभूते, यत्र यत्र गोत्वं वर्तते तत्र सर्वत्र नीलरूपवत्वं वर्तते इति वक्तुं न शक्यते। श्वेतगवि तु नीलरूपवत्वं नास्ति, नीलरूप अभावः एव अस्ति। अतः श्वेतगवि नीलरूप अभावात् अव्याप्तिदोषः। असम्भवदोषः नाम लक्ष्यमात्रे कुत्रापि लक्षण असत्वं, यथा गोः एकशपवत्वं, गोसामान्यस्य द्विशपवत्वेन एकशपवत्वस्य कुत्रापि असत्वात्। यदि गोः लक्षणं एकशपत्वम् इति वदामः, एकशपवत्वम् इति वदामः, तर्हि एकशपवत्वं कुत्रापि गोषु नास्ति, सर्वत्र द्विशपवत्वमेव वर्तते। अतः असम्भवदोषः लक्ष्यमात्रे कुत्रापि, इत्युक्ते यद् लक्षणम् इति स्वीकुर्मः एकशपवत्वं, तद् लक्ष्ये कुत्रापि नास्ति, अतः लक्षणस्य असत्वं, लक्षणं कुत्रापि नास्ति, अतः असम्भवदोषः। इदानीं तत्र अग्रिमपरिष्कारलक्षणं यद् निष्कृष्टलक्षणं यद् वदति तस्य विषये अग्रिमकक्षायां वक्ष्यामि। तर्हि अत्र स्थगनं कुर्मः। धन्यवादाः, नमस्कारः।